ओंकारबिंदुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मुख्यमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाजिनाथम्। अथ श्रीमद्भागवत महापुराण तृतीय स्कंध पंचविंशोऽध्यायः। देवहूतिंक प्रश्न तथा भगवान कपिलंक द्वारा भक्ति जोगर महिमा प्रतिपादन। शौनक उवाच कपिलस्तत्त्वसंख्याता भगवानात्ममायया जात स्वयमजः साक्षात् आत्मप्रज्ञप्तये नृणां न ह्यस्य वर्ष्मणः पुंसां वरिम्ण सर्वयोगिनां विश्रुतो श्रुतदेवस्य भूरि तृप्यन्ति मे शवः। यद्यद्विदत्ते भगवान् स्वच्छन्दात्मा आत्ममायया तानि मे श्रद्धानस्य कीर्तिन्यान्यानुकीर्तय। सुत उवाच द्वैपायन सखस्त्वेवं मैत्रेयो भगवान् तथा प्राहेदं विदुरं प्रीत अन्वीक्षिक्यां प्रचोदितः। मैत्रेयो उवाच पितरि प्रस्थितेरन्यं मातुः प्रियचिकीर्षया तस्मिन् बिन्दुसरोवात्सि भगवान् कपिलः। तमासीनम् अकर्माणं तत्त्वमार्गाग्रदर्शनं स्वसुतं देवहूत्याः धातु संस्मरति वचः। देवहूतिरुवाच निर्भिन्ना नितरां भूमन् असदीन्द्रियतर्षणात् येन सम्भाव्यमानेन प्रपन्नन्धं तमः प्रभो। तस्य त्वं समतमसुन्धस्य दुष्पारस्याद्यपारगं सचक्षुर्जन्मनामन्ते लब्धं मे त्वदनुग्रहात्। जवाद्यो भगवान् पुंसाम् ईश्वरो वै भवान् किल लोकस्य तमसान्धस्य चक्षुसूर्य इवोदितः। अथ मे देव सम्मोहं प्राक्रष्टुं त्वमहर्षि जो वग्रहो अहम् एमम् इत्येषं तस्मिन् योजितस्त्वया। तं त्वागताहं शरणं शरण्यं सुहृत् संसारतरोः कुठारं जिज्ञासयाहं प्रकृतेः पुरुषस्य नमामि सिद्धर्म विदां वरिष्ठं। मैत्रेयो उवाच इति सोमातुर्निरव अग्नमीप्सितं निशम्य पुंसामपवर्गवर्धनं धियाभिनन्द्यात्मवतां सतां गतिर्बभाष ईषत्स्मित शोभिताननः।
श्रीभगवानुवाच योगो आध्यात्मिकः पुंसां मतो निःश्रेयसाय मे अत्यन्तो परित्यज्यत्र दुःखस्य च सुखस्य च तमिमं ते प्रवक्ष्यामि यम् अवोचं पुरा नघे ऋषीणां श्रोतुकामानां योगं सर्वाङ्गनैपुण्यम् चेत खल्वस्य बन्धाय मुक्तये चात्मनो मतं गुणेषु सक्तं बन्धाय रतं वा पुंसि मुक्तये अहं माभिमानोच्चैः कामलोभादिभिर्मलैः बीतं यदा मनः शुद्धं दुःखं सुखं समम् तदा पुरुषात्मानं केवलं प्रकृतेः परं निरन्तरं स्वयं ज्योतिरणिमानम् अखण्डितं ज्ञानवैराग्ययुक्तेन भक्तियुक्तेन चात्मना परिपश्यतु दासिनं प्रकृतिं च हतोजसम् न युज्यमानया भक्त्या भगवत्याखिलात्मनि सदृशोऽस्ति शिवः पन्था योगिनां ब्रह्मसिद्धये प्रसङ्गम् अजरं पाशम् आत्मनः कवयो विदुः स एव साधुषु कृतो मुख्यद्वारम् अपावृतम् तितिक्षवः कारुणिका सुहृदः सर्वदेहिनाम् अजातशत्रवः सन्ताः साधवः साधुभूषणा मयन्यनेन भावेन भक्तिं कुर्वन्ति ये दृढं मत्कृते त्यक्तकर्माण्यः त्यक्तस्वजनबान्धवाः मदाश्रया कथामृष्टा शृण्वन्ति कथयन्ति च तपन्ति विविधास्तापा नैतन्मद्गदचेतसः त एते साधवः साध्वी सर्वसङ्गविवर्जिता सङ्गस्ते स्वथते प्रार्थ्यः सङ्गदोषहराहिते सतां प्रसङ्गान् मम बीजसंविदो भवन्ति हृत्कर्णरसायनः कथाः तज्जोषणादास्वपवर्गवर्त्मनि श्रद्धारतिर्भक्ति अनुक्रमिष्यति भक्त्या पुमान् जातो विराग इन्द्रियात् दृष्टश्रुतान्मत्र रसानुचिन्तया चित्तस्य जत्रो ग्रहणे योगयुक्तो जतिष्यते रुजुर्भिः योगमार्गैः असेवायां प्रकृतेर्गुणानां ज्ञानेन वैराग्यविजृम्भितेन योगेन मयर्पितया च भक्त्या मां प्रत्यगात्मान् मिहावरुन्धे देवहूतिरुवाच काचित् त्वयुचिता भक्तिः कीदृशी मम गोचरा जया पदन्ते निर्वाणं मन्दसन्नाश्रवाम् यो योगो भगवद्बाणो निर्वाणात्मस्तयोजित कीदृशः कतिचाङ्गानि जतस्तत्त्वावबोधनम् तदेतन्मे विजानीहि यथाहं मन्दधिर्हरे सुखं बुद्धेय दुर्बोधं जोषा भवतनुग्रहात् मैत्रेयोवाच विदित्वार्थं कपिलो मातुरित्थं जातस्नेहो यत्र तन्वाभिजात तत्त्वाम्नायं दत्प्रवदन्ति साङ्ख्यं प्रोवाच वै भक्तिवितानयोगम् श्रीभगवानुवाच देवानां गुणलिङ्गानाम् अनुश्रवीककर्मणां सत्त्व एवैकमनसो वृत्तिः स्वाभाविकी तुजा अनिमित्ता भागवती भक्तिसिद्धैर्गरीयसी जरयत्यासुजाकोशं निर्गिन्नमरुळो यथा नैकात्मतां मे स्पृहयन्ति केचिन् मत्पादसेवाभिरता मदीहा जेन्योन्योतो भगवता प्रसज्य सभाजयन्ते मम पौरुषाणि पश्यन्ति ते मे रुचिराणं व्यसन्तः प्रसन्नवक्त्रारुणलोचनानि रूपाणि दिव्यानि वरप्रदानि साकं वाचं स्पृहणीयां वदन्ति तर्दर्शनीया वयवैरुदारं विलाससहासे खितवामसुक्ते हृतात्मनो हृत प्राणांश्च भक्तिर्
अनिच्छतो मे गतिमन्वीं प्रयुङ्क्ते अथो विभूतिं मम माया विनस्ताम् ऐश्वर्यं अष्टाङ्गमनो प्रवृतं श्रियं भागवतीं बाष्पय हयन्ति भद्रां परस्य मे तेषु स्नुवते तु लोके न कर्हि चिन्मत्परा सन्तरूपे नङ्ख्यन्ति नो मे निमिषो लढीयति येषामहं प्रियात्मसुतश्च सखा गुरुः सुहृदो दैवमिष्टम् इमं लोकं तथैवामुम् आत्मानम् उभयामिनम् आत्मानम् अनुजे चेह जेराय वसवो गृहा विसृज्य सर्वानन्यांश्च मामेवं विश्वतो मुखं भजन्त्यं नन्यया भक्त्या तन्नृत्योरतिपारे नान्यत्र मद्भगवतः प्रधानपुरुषेश्वरात् आत्मनः सर्वभूतानां भयं तीव्रं निवर्तते मद्भयात् वाति वातोऽयं सूर्यस्तपति मद्भयात् वर्षतीन्द्रो दहत्यग्निर्मृत्युश्चरति मद्भयात् ज्ञानवैराग्ययुक्तेन भक्तियोगेन योगिनः क्षेमाय पादमूलं मे प्रविशन्त्य कुतो भयम् एतावानेव लोकस्मिन् पुंसां निःश्रेयसोदयः तीव्रेण भक्तियोगेन मनोमयर्पितं स्थिरम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कपिलोपाख्याने पञ्चविंशोऽध्यायः भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोषो न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।